ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य तत्र द्वितीयः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तस्मिन् द्वितीये पाठे वयं तत्र अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रम् आदाय चिन्तनं कृतवन्तः। तस्य चिन्तनं च क्रियमाणम् अपि वर्तते। तत्र आदौ तावत् सूत्रे अर्थवदग्रहणं किमर्थं क्रियते तस्य प्रयोजनं दृष्टं। तत्र प्रतिवर्णं प्रातिपदिकसंज्ञा यथा न स्यात् तदर्थम् अर्थवदग्रहणं क्रियते। केवलस्य वर्णस्य च अर्थवत्वं न भवति। ततः तत्र अधातुः इति ग्रहणं कुतः क्रियते? तत्र अहन् इत्यत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः यथा न स्यात् तदर्थम् अधातुः इति ग्रहणं क्रियते। ततः प्रत्ययान्तस्य नैव प्रत्ययस्य कस्यचित् प्रातिपदिकसंज्ञा न स्यात् तदर्थम् अप्रत्ययः इत्युच्यते। नाम प्रत्ययभिन्नस्य प्रातिपदिकसंज्ञा भवति इति उच्यते। नाम प्रत्ययस्य प्रातिपदिकसंज्ञा न भवति। अतः हरिषु करोषि इत्यादिषु हरिषु इत्यत्र सुप् प्रत्ययः करिषु करोषि इत्यत्र च सिप् प्रत्ययः तयोः उभयोः प्रातिपदिकसंज्ञा न भवति। अन्यथा प्रातिपदिकत्वात् तत्र पुनः सुपुत्पत्तिः स्यात्। हरिषु इत्यस्मात् अपि पुनः सुपः उत्पत्तिः स्यात्। करोषि इत्यस्मादपि सुपः उत्पत्तिः स्यात्। सा च सुपः उत्पत्तिः हरिषु करोषि इति एतेभ्यः अनिष्टा अनिष्टरूपं भवति। अनिष्टता लभ्यते। सा यथा न स्यात् तदर्थं प्रकृते तत्र अस्माभिः प्रत्ययस्य प्रातिपदिकसंज्ञा न भवति इत्येतदर्थं सूत्रे अप्रत्ययः इति पठ्यते। एतावान् विशेषः तत्र अस्माभिः अनेकस्य पूर्वोत्तरपक्षस्य उपस्थापनेन गतपाठे पठितः। एतत् सूत्रसम्बद्धः। ततः तत्र गतपाठस्य अन्ते व्याख्यायाः या पङ्क्तिः आसीत् सा च एवमासीत्। हरिषु करोषि इत्यत्र सुप्सिपोः अर्थवत्वात् अप्रत्ययान्तत्वात् च प्रातिपदिकत्वे प्राप्ते तन्निवृत्त्यर्थम् अप्रत्ययः इति प्रत्ययपर्युदासः इति। समीचीनम् इति गतपाठे अस्माभिः पठितम्। अयं द्वितीयः पाठः अजन्तपुल्लिङ्गप्रकरणस्य सम्पन्नः। अधुना तावत् तृतीयः पाठः अस्य अजन्तपुल्लिङ्गप्रकरणस्य भवति तत्र आरब्धः। तत्र इदानीम् अस्माभिः नाम तदेव प्रत्ययस्य प्रातिपदिकसंज्ञा न भवति तदर्थम् अप्रत्ययः इत्युच्यते सूत्रे। तदर्थं तत्र निषेधः यः कृतः तत्र पुनः कश्चन पूर्वपक्षः उपस्थाप्यमानः वर्तते। अतः इदानीम् अग्रे पूर्वपक्षिणा किं न वक्तव्यं
नाम एवं न वक्तव्यं तद् उच्यमानं वर्तते। किं पश्यन्तु, न च अत्र सुप्सिपोः व्यपदेशिवद्भावेन, नाम सुप् यः वर्तते, सिप् च यः वर्तते, तयोः उभयोः अपि व्यपदेशिवद्भावेन प्रत्ययान्तत्वात्, प्रत्ययान्तपर्युदासेन एव प्रातिपदिकत्वनिवृत्तिसम्भवात् किं प्रत्ययपर्युदासेन इति वाच्यम्। कश्चन विचारः। व्यपदेशिवद्भावः कदाचित् भवद्भिः पूर्वं श्रुतः स्यात्, एवं खलु। तत्र विशेषेण अस्माभिः अचोन्त्यादिति इति सूत्रं खलु पठितं। तत्र राम इत्यादिषु शब्देषु मकारोत्तरवर्ती यः अकारः सः टिसंज्ञकः उच्यते। नाम तत्र तस्य टिसंज्ञा भवति। अथवा शक अन्धो, कर्क अन्धो इत्यत्र शक अन्धः इत्यादिषु विद्यमानः यः अन्ते अकारः तस्य टिसंज्ञा उच्यते। परन्तु सः आदिस्तु कस्यापि नास्ति। यथा मनस्, जगत्, राजन् इत्यादिषु नकारात् पूर्वम् अकारः भवति, तदकारसहितस्य टिसंज्ञा तत्र उच्यते। तर्हि अयं कस्य आदिः इति चेत् तत्र आद्यन्तवदेकस्मिन्, नाम एकस्मिन्नेव तत्र आद्यन्तवद्भावः आरोप्यते, सः व्यपदेशिवद्भावः इत्युच्यते। एकस्मिन्नेव आद्यत्वं, मध्यत्वम्, अन्तत्वं वा यः आरोप्यते, यः अध्यारोप्यते अथवा अतिदिश्यते, सः व्यपदेशिवद्भावो भवति। तं व्यपदेशिवद्भावमेव आदाय प्रकृते पूर्वपक्षी कथयन्नस्ति, भोः हरिषु करोषि इत्यत्र प्रत्ययस्य प्रातिपदिकसंज्ञा वारणीया इति खलु विषयः। तदर्थम् अप्रत्ययः इति कुतः अप्रत्ययान्तः इति विषयः खलु। तत्र आवृत्य अप्रत्ययान्तः इति खलु उक्तं। तेनैव नाम अयं प्रत्ययः स्वस्य एव अन्ते भवति। व्यपदेशिवद्भावेन अयं प्रत्ययः स्वस्य एव अन्ते भवति। नाम अयमेव मध्यमः, अयमेव आद्यः, अयमेव मध्यमः, अयमेव च अन्त्यः। अतः व्यपदेशिवद्भावेन एषः प्रत्ययः स्वस्य एव अन्ते भवति। नाम अयं प्रत्ययः स्वस्य स्वयं कः अयं स्वयं प्रत्ययः। तर्हि स्वस्य एव अन्ते यदि एषः स्यात् इति कथयामः, तर्हि अयं प्रत्ययः इदानीं स्वस्यैव अन्ते लब्धः इति कृत्वा इदानीम् अयं प्रत्ययान्तः सिद्धः। नाम करोषि इत्यत्र सिप्, हरिषु इत्यत्र सुप्, व्यपदेशिवद्भावेन स्वस्य एव अन्ते लब्धः। नाम प्रत्ययान्तत्वम् अस्य सम्पन्नम्। प्रत्ययान्तत्वम् अस्य सम्पन्नम् इति कृत्वा प्रत्ययान्तस्य प्रातिपदिकसंज्ञा न भवति इति पर्युदासेन एव प्रातिपदिकसंज्ञायाः निवारणं भवति वा न वा। किमर्थम् अप्रत्ययः इति वक्तव्यम्? तदेव प्रकृते पूर्वपक्षिणा उच्यमानं वर्तते। तथा न भवता वक्तव्यम् इति तत्र उत्तरपक्षी तस्य कृते कथयन्नस्ति। नाम न च इत्थं वाच्यं। तदेव पुनः पश्यन्तु पङ्क्तिम्। इदानीं विषयस्पष्टता स्यात् इति चिन्तयामि। किमुक्तं, न च अत्र सुप्सिपोः व्यपदेशिवद्भावेन प्रत्ययान्तत्वात्, प्रत्ययान्तपर्युदासेन एव, नाम प्रत्ययान्तस्य निषेधेन एव, प्रातिपदिकसंज्ञायाः निषेधेन एव प्रातिपदिकत्वनिवृत्तिसम्भवात्, नाम प्रातिपदिकत्वस्य निवृत्तिः भवति। भोः किं प्रत्ययपर्युदासेन इति वाच्यं। नाम प्रत्ययपर्युदासेन किं प्रयोजनम्? नाम इति न वाच्यम्, इति न भवता वक्तव्यं पूर्वपक्षिणा। तर्हि कथयति, प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति परिभाषया। तत्र उच्यते प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा पूर्वमपि श्रुता वर्तते अस्माकं। पठिष्यते तु अग्रिमेषु प्रकरणेषु इति उक्तमेव। नाम मूले तु अग्रे
आगमिष्यति। एवं खलु प्रत्ययग्रहणे यस्मात् सविहितः नाम सः विहितः कः प्रत्ययः विहितः तदादेस्तदन्तस्य ग्रहणम् इति परिभाषया प्रकृतिप्रत्ययसमुदायस्य एव प्रत्ययान्तता प्रत्ययान्ततया नाम प्रकृतिप्रत्ययसमुदायः यः भवति तस्य एव प्रत्ययान्तता भवति। तया प्रत्ययान्ततया केवलप्रत्यययोः सुप्सिपोः परिदासालाभात् इति केवलयोः तत्र केवलप्रत्यययोः नाम सुप्सिपोः परिदासनं तत्र प्रातिपदिकसंज्ञायाः परिदासः नाम निषेधः तस्य निषेधस्य अलाभः नाम प्राप्तिः न भवति इति। एतदनन्तरं पूर्णविरामः व्याख्यायां स्थापनीयः तत्र अर्धविरामः दृश्यते तस्य अपेक्षा नास्ति तत्र नाम तस्य निवारणं जातं नाम पूर्वपक्षिणा यः पक्षः उत्थापितः सः न वक्तव्यः कुतः न वक्तव्यः तस्य निवारणम् एतया पङ्क्त्या कृतं परन्तु तत्र पङ्क्तेः समन्वयनम् इतोपि सरलतया करोमि सकृत् भवद्भिरपि तत्र अवगन्तुं प्रयासो विधेयः। पूर्वपक्षिणा यः पक्षः उपस्थापितः सः अवगतश्चेत् तर्हि उत्तरपक्षिणा उच्यमानेन समाधानेन तस्य निवृत्तिरपि भविष्यत्येव। सम्यक्। तर्हि तत्र उच्यते न किमुक्तवान् नाम प्रत्ययग्रहणे यस्मात् सः विहितः तदादेस्तदन्तस्य ग्रहणं नाम प्रत्ययः यस्मात् विधीयते तदादेः अपि च तदन्तस्य एव ग्रहणं भवति एवं खलु। नाम प्रकृतिप्रत्ययसमुदायस्य एव प्रत्ययान्तता इत्युच्यते। प्रत्ययस्य प्रत्ययान्तता न भवति नाम व्यपदेशीवद्भावः प्रकृतिप्रत्ययविषये न भवति। व्यपदेशीवद्भावस्य प्रत्ययग्रहणे यस्मात् सः विहितः तदादेशदन्तस्य ग्रहणम् इति परिभाषया प्रत्ययविषये निवृत्तिः भवति कस्य व्यपदेशीवद्भावस्य। अतः अपि च प्रत्ययः यः सः न प्रकृतिः प्रत्ययः प्रकृतिः प्रकृतिः एवं खलु। तर्हि प्रकृतिप्रत्ययसमुदायस्य एव प्रत्ययान्तता नाम प्रत्ययान्तता प्रकृतिप्रत्ययसमुदायस्य एव उच्यते। प्रत्ययः कदापि प्रत्ययस्य अन्ते व्यपदेशीवद्भावेनापि न लभ्यते इति उच्यमानं वर्तते। कुतः? अनया परिभाषया प्रत्ययविषये विशिष्टः नियमः खलु उक्तः वर्तते। अतः तद्विषये तत्र व्यपदेशीवद्भावो न प्रवर्तते। व्यपदेशीवद्भावव्यवस्थायाः अपाकरणं कृत्वा एषा व्यवस्था का व्यवस्था प्रत्ययग्रहणे यस्मात् सः विहितः तदादेस्तदन्तस्य ग्रहणम् इति उक्तं। केवलप्रत्यययोः सुप्सिपोः परिदासालाभात् नाम केवलप्रत्यययोः प्रत्ययान्ततायाः ग्रहणं प्रत्ययान्तता न भवति इति एतत् परिभाषा बलात्। अतः हरिषु करोषि इत्यत्र प्रकृतिप्रत्ययसमुदायस्य एव तत्र प्रत्ययान्तता उच्यते। प्रत्ययस्य प्रत्ययान्तता व्यपदेशीवद्भावेनापि तत्र न भवति इति उच्यमानं वर्तते। अतः अप्रत्ययः इति निषेधः वक्तव्य एव भोः। प्रत्ययस्य प्रातिपदिकसंज्ञा मा भूत् तदर्थम् अप्रत्ययः इत्यस्य अपेक्षा नूनमेव तत्र वर्तते एव भोः इति। एवं खलु इति अप्रत्ययः इति कुतः उच्यते तस्य प्रयोजनं तस्य दलप्रयोजनम् अप्रत्ययः इति दलप्रयोजनम् अस्माभिः एतावता स्फुटीकृतम्। इदानीं दलप्रयोजनान्तरं द्रष्टव्यम्। तत्र अप्रत्ययः इत्यस्य तत्र इति आवर्तते इत्युक्तं खलु पूर्वं नाम तस्य आवर्तनं भवति। अप्रत्यय इत्यावर्तते तद्व्याख्यानात् व्याख्यानञ्च भाष्यादिग्रन्थान् दृष्ट्वा प्रयोगव्यवस्थाञ्च दृष्ट्वा भवति। भाष्येऽपि एतादृशं व्याख्यानं प्रयोगं दृष्ट्वैव भवति। एवं खलु एवं तर्हि तत्र
आवृत्या तत्र अप्रत्ययान्तः इति यदुक्तं, धातुं प्रत्ययं प्रत्ययान्तञ्च वर्जयित्वा, नाम प्रत्ययान्तस्यापि यः निषेधः उक्तः प्रातिपदिकसंज्ञायाः, सः निषेधः कुतः, किमर्थः सः निषेधः, तद्विषये अग्रे उच्यते। किं पश्यन्तु, अप्रत्ययान्त इति किम्? तत्रापि इदमेव उदाहरणं दीयते। किं? हरिषु करोषि। हरिषु इति प्रत्ययान्तं वर्तते, करोषि इत्यपि प्रत्ययान्तं वर्तते। हरिषु इत्यत्र सुप्, हरिषु इति पदस्य अन्ते सुप् इति प्रत्ययः वर्तते। करोषि इत्यस्य अन्ते सिप् इति प्रत्ययः वर्तते। कथयति? अत्र प्रकृतिप्रत्ययसमुदाययोः, नाम प्रकृतिप्रत्यययोः एकः समुदायः हरिषु, प्रकृतिप्रत्यययोः अपरः समुदायः करोषि। अनयोः द्वयोः समुदाययोः प्रत्ययभिन्नत्वात् अर्थवत्वाच्च, एवं खलु? नाम नाम मिलितयोः अनयोः प्रत्ययत्वं नास्ति। प्रत्ययत्वं तु केवलं सुपः वा सिपः वा अस्ति। यदा उभयोः अपि मेलनं कृतं, हरिषु इति करोषि इति च यदा साधितं, तदा नाम द्वयोः अपि अनयोः समुदाययोः प्रत्ययभिन्नत्वं वर्तते। प्रत्ययभिन्नत्वं वर्तते, किञ्च अर्थवत्वमपि वर्तते। धातुं प्रत्ययान्तञ्च वर्जयित्वा, धातुस्तु नास्ति अयं, प्रत्ययोऽपि नास्ति। प्रत्ययस्तु केवलः सुप् अथवा सिप्। परन्तु यदा उभयोः नाम प्रत्ययविहितः पदं निष्पन्नं, तदा तु तद् न प्रत्ययः न च प्रकृतिः, तत्तु प्रकृतिप्रत्यययोः कश्चन समुदायः, हरिषु करोषि इति च। परन्तु अर्थवत्वम् अस्ति, अर्थवत्वम् अस्ति, प्रत्ययान्तत्वं चास्ति। ज्ञायते? अर्थवत्वं तु अस्ति एव, परन्तु प्रत्ययान्तत्वम् अस्ति। प्रत्ययत्वं नास्ति इति सत्यं, परन्तु प्रत्ययान्तत्वं वर्तते। एवं खलु? तर्हि तत्र कथयति? अर्थवत्वाच्च प्रातिपदिकत्वं मा भूत्। तर्हि अस्य प्रत्ययान्तत्वस्य प्रातिपदिकत्वं यथा न स्यात्, तदर्थं प्रत्ययान्तत्वस्य निषेधः अर्थवत्सूत्रे वक्तव्य एव इति तत्र उदाह्रियते। नाम इदं तत्र उदाहरणं पुरस्कृत्य प्रत्ययान्तः यः भवति तस्य प्रातिपदिकसंज्ञा न भवति इति यदुक्तं, तस्य प्रयोजनं एषु वर्तते। नाम उदाहरणाय इदं प्रदत्तम्, अन्यत्र तत्र सर्वत्र अवगन्तव्यं, यत्र यत्र अन्ते प्रत्ययः दृश्यते तस्य च प्रातिपदिकसंज्ञायाम् अनिष्टता काचित् लभ्यमाना भवति, तस्य अर्थवदसूत्रे एव अप्रत्ययान्तः इति आवृत्त्या योऽयम् अर्थः लब्धः, तस्य अर्थस्य निषेधः तत्र अस्माभिः वक्तव्य एव। समीचीनम्। ततश्च क्वचित् कश्चन अपवादः अग्रे पठिष्यते। अग्रिमं सूत्रं यद् अस्माभिः पठ्यमानं वर्तते, तेन प्रत्ययान्तानामपि प्रातिपदिकसंज्ञा वक्ष्यते, परन्तु न सर्वस्यापि प्रत्ययस्य, परिगणितानां विशिष्टानामेव प्रत्ययान्तानां प्रातिपदिकसंज्ञा अग्रिमेण सूत्रेण वक्ष्यते तत्र। समीचीनम्। एवञ्च एतावान् विषयः एतत् सूत्रगतः भवति। अर्थवदधातुरप्रत्ययः प्रातिपदिकम्। अयं विषयः अत्र यदि सुष्ठुतया अस्माभिः अवधार्यते, तर्हि भाष्यादिषु ग्रन्थेषु अथवा उद्ग्रन्थेषु, शेखरादिषु ग्रन्थेषु अनायासमेव अस्माकम् अवगमनं भवति। समीचीनम्। अधुना अस्माभिः अग्रिमं सूत्रं प्रविश्यते। अग्रिमञ्च सूत्रं तत्र भवत्येवं कृत्तद्धितसमासाश्च इति। तत्र सूत्रे द्वे पदे स्तः।
कृत्तद्धितसमासाः। समीचीनं। पदान्तरं भवति च। सम्यक्। तत्र प्राक्तनसूत्रात् प्रातिपदिकम् इति अनुवर्तते इति वक्ष्यति, व्याख्याता वक्ष्यति। आदौ वयम् अस्य विग्रहं पश्यामः। विग्रहम् अपि व्याख्याता एव तत्र कथयन् अस्ति। किं पश्यन्तु, आरम्भे एव कृच्च तद्धितश्च समासश्चेति विग्रहः इति। एवं खलु? नाम अत्र इतरेतरयोगद्वन्द्वः वर्तते। कृच्च तद्धितश्च समासश्च कृत्तद्धितसमासाः प्रथमाविभक्तेः बहुवचनान्तम् इदं रूपं भवति। एवं किल? कथयति अग्रे, पूर्वसूत्रात् प्रातिपदिकमित्यनुवर्तते। तद् पूर्वमपि उक्तं, व्याख्यात्रापि उक्तम्। अधुना अस्तु, अग्रे पश्यामः। बहुवचनान्ततया विपरिणम्यते इति। नाम प्रातिपदिकमिति यदनुवर्तते तस्य बहुवचनान्ततया विपरिणामो भवति, बहुवचनान्ततया प्रकृते तद् लभ्यते इति। अतः एव मूले सूत्रार्थे प्रातिपदिकसंज्ञाः इति श्रूयते। सम्यक्। ततः अग्रे किं कथयति पश्यन्तु। प्रत्ययग्रहणपरिभाषया कृत्तद्धित इति तदन्तग्रहणम्। प्रत्ययग्रहणपरिभाषा नाम एषः उपरि सद्येव श्रुता खलु अस्माभिः। प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति। एतामेव परिभाषां वयं लाघवेनापि कथयामः। किं? प्रत्ययग्रहणे तदन्ताः ग्राह्याः। अतः एषा परिभाषा प्रायशः ग्रन्थान्तं पुनः पुनः श्रोतुं लप्स्यते। अतः अधुनैव अस्याः अर्थचिन्तनमपि कुर्वन्तु। प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति लाघवेनापि एषा परिभाषा उच्यते इत्यपि भवन्तः बुद्धौ तत्र स्थापयन्तु। समीचीनम्। एवं तर्हि तत्र नाम किं कथयति? प्रत्ययग्रहणपरिभाषया कृत्तद्धित इति तदन्तग्रहणं नाम कृत्तद्धितसमासाश्च इत्यत्र कृत्तद्धित् इति खलु पठितं। सम्यक्। व्याख्यायां कृतद्धित इति जातमस्ति। तत्र कृत् एकः तकारः इतोपि स्थापनीयः। यदि भवतां पुस्तके तत्र पाठः सम्यक् अस्ति तर्हि तु नास्ति क्लेशः। भवतु। तर्हि कृत् कस्यचित् प्रत्ययसमुदायस्य नाम, अथवा तत्र धातोः कृदतिङ् इति तृतीयाध्यायस्य प्रथमे पादे पठ्यते, अग्रे ज्ञास्यते। एवं खलु? तत्र तव्यत्तव्यानि अरः अणुतृचौ इत्यादयः तत्र प्रत्ययाः कृतसंज्ञकाः भवन्ति। तत् पठ्यते, अग्रे पठिष्यते। एवमेव तद्धितप्रत्ययाः अपि वर्तन्ते। चतुर्थाध्यायस्य प्रथमे पादे तद्धिताः इति अधिकारः क्रियते। ततः आरभ्य नाम तद्धिताः इति सूत्रादारभ्य पञ्चमाध्यायस्य समाप्तिं यावत् तद्धितप्रत्ययाः भवन्ति। महदेव प्रकरणम्, अष्टाध्याय्यां बृहत्तमं प्रकरणं भवति। अग्रे पठिष्यते अस्माभिः। समासादीन् समाप्य ततः परं पठिष्यते तद्धितप्रकरणे। समीचीनम्। अपि च कृतप्रत्ययानां तु अधिकारः तदेव। तृतीयाध्यायस्य प्रथमपादादारभ्य तृतीयाध्यायसमाप्तिं यावत् कृतः भवन्ति। तेषां कृतसंज्ञा इति भवति। नाम धातोः अधिकारः अष्टाध्याय्यां यत्र वर्तते तृतीयाध्याये, तस्मिन् धातोः अधिकारे तिङ्भिन्नाः प्रत्ययाः कृतः भवन्ति। नाम तिप्तस्झि सिप्तस्थः इत्यादि इति तत्र तिपः आरभ्य इड्महि महिङ् इति महिङ् प्रत्ययं यावत् 18 तत्र प्रत्ययाः लादेशभूताः ये उक्ताः, तान् विहाय अन्येषाम् अपि सर्वेषां धातोः अधिकारे धातोः विहितानां प्रत्ययानां कृत् इति संज्ञा भवति। इदमपि अत्र सामान्येन बुद्धौ स्थापनीयं।
सूत्रस्य अवगमनाय सूत्राणां च उदाहरणानां च अवगमनाय तत्र सरलता काचित् भविष्यति भवतु नाम। अतः तदन्तग्रहणं किमुक्तं? तदन्तग्रहणं कथं? परिभाषया। का परिभाषा? प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति। प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणं। तदादेः ग्रहणम् इत्यस्य किं प्रयोजनं तत्तु अग्रे ज्ञास्यते। सद्यः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इत्येव तत्र मन्तव्यम्। सम्यक्। अतः कृत् सूत्रे यत् पठितं कृत् तेन किं ग्राह्यं? कृदन्तं शब्दस्वरूपं किमपि, अर्थात् कृत् प्रत्ययान्तं शब्दस्वरूपं किमपि। एवं तद्धित् इत्यनेन किं ग्राह्यम्? अर्थात् तद्धित् प्रत्ययान्तं शब्दस्वरूपम् इत्यर्थः। एवं खलु? अग्रे किं कथयति पश्यन्तु। तदाह कृत्तद्धितान्ता वित्यादिना। मूले पश्यन्तु, सूत्रार्थं पश्यन्तु। कृत्तद्धितान्तौ समासाश्च, नाम कृत्तद्धितान्तौ शब्दौ इत्यर्थः। नाम तेन एकवचनेन तत्र अथवा द्विवचनेन तत्र सर्वे अपि कृदन्ताः, सर्वे अपि तद्धितान्ताः अत्र अवगन्तव्याः इत्यर्थः। नाम कृदन्ताः नाम कृतप्रत्ययान्ताः ये भवन्ति शब्दाः तेषां, तद्धितप्रत्ययान्ताश्च ये भवन्ति शब्दाः तेषां प्रातिपदिकसंज्ञा भवति। अपि च समासानामपि प्रातिपदिकसंज्ञा प्रकृते उच्यते। प्रातिपदिकसंज्ञाः स्युः इत्युक्तम्। एवं खलु? तर्हि तत्र अग्रे उच्यते कृत्तद्धितान्तयोः प्रत्ययान्तत्वात् पूर्वसूत्रेण अप्राप्तौ कृत्तद्धितग्रहणम्। प्राक्तनसूत्रमस्ति खलु, अर्थवदतः तु रप्रत्ययः प्रातिपदिकम्। तत्र उक्तं खलु प्रत्ययान्तस्य प्रातिपदिकसंज्ञा न भवति इत्युक्तं खलु। परन्तु इति नोक्तं कीदृशप्रत्ययान्तस्य प्रातिपदिकसंज्ञा भवति, कीदृशप्रत्ययान्तस्य च न भवति इति तु नोक्तं खलु। तर्हि अत्र कृत्तद्धितग्रहणेन इदं सिद्धं भवति यत् पूर्वसूत्रेण प्रत्ययान्तस्य प्रातिपदिकसंज्ञायाः यः निषेधः उक्तः सः निषेधः प्रकृते न प्रवर्तते। नाम कृतप्रत्ययानां विषये, तद्धितप्रत्ययानां च विषये सः निषेधः न प्रवर्तते इति। एवं खलु? तथा तदेव कृत्तद्धितान्तयोः प्रत्ययान्तत्वात्, तदेव एषा पङ्क्तिः अस्याः समन्वयनं कृतमेव। अग्रे आगच्छामि। केवलयोः कृत्तद्धितयोः संज्ञायां प्रयोजनाभावात् संज्ञाविधौ इति निषेधः अत्र न प्रवर्तते, निषेधः अत्र न भवति इति। अस्याः पङ्क्तेः इदानीं विशेषेण समन्वयनं कर्तव्यम् अस्ति, श्रोतव्यम् अस्ति। एतत् सम्बद्धः विचारः ईषदस्माभिः पूर्वं श्रुतः, भवन्तः स्मरेयुः यदि। तद् प्रत्ययान्तसन्दर्भे किमुक्तं तत्र संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति वा न वा? संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति खलु उच्यते। तस्य प्रयोजनमपि अस्माभिः तत्र लाघवेन दृष्टं। किं? तत्र तरप्तमपौघः, कुमारी गौरितरा इत्यादि तत्र मया उक्तमासीत्, विशेषेण अग्रे पठिष्यति इति उक्तमासीत्। तस्य नियमस्य अथवा प्रत्ययग्रहणे तदन्ताः ग्राह्याः इत्यस्य अपवादपरिभाषा या का, संज्ञाविधौ तदन्तग्रहणं नास्ति, प्रकृते संज्ञाविधिः क्रियमाणः वर्तते। कः सः विधिः इति चेत् प्रातिपदिकसंज्ञाविधिः। एवं खलु? अतः संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति प्रवर्तते खलु, इति नियमः अस्ति खलु। तर्हि सः अपि अत्र प्रवर्ततां खलु। सः यदि अत्र प्रवर्तते
तर्हि तु कृदन्तानां तद्धितान्तानां च प्रातिपदिकसंज्ञैव न भविष्यति। प्रातिपदिकसंज्ञा एव यदि न स्यात् तर्हि ततः सुबुत्पत्तिः अपि न भविष्यति वा न वा? प्रथमायाः उत्पत्तिरेव न भविष्यति वा न वा? पदत्वं तर्हि न सम्पत्स्यति वा न वा? तर्हि का युक्तिः सा आश्रयणीया येन संज्ञाविधौ प्रत्ययग्रहणं नास्ति, संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इत्यस्याः परिभाषायाः प्रकृते प्रवृत्तिः न स्यात्। तदर्थं तत्र तदेव कथयन् अस्ति। किं केवलयोः कृत्तद्धितयोः संज्ञायां प्रयोजनाभावात्। नाम केवलस्य कृत्प्रत्ययस्य प्रातिपदिकसंज्ञा उच्यते, नाम तदन्तस्य न उच्यते। नाम तदन्तस्य निषेधं यदि अङ्गीकुर्मः, एवमेव केवलस्य तद्धितप्रत्ययस्य कस्यचन प्रातिपदिकसंज्ञां कथयामः, तद्धितान्तस्य प्रातिपदिकसंज्ञा न भवति संज्ञाविधौ प्रत्ययग्रहणे ग्रहणं न भवति इति परिभाषाबलात् तद्धितान्तस्य प्रातिपदिकसंज्ञां न स्वीकुर्मः, अपि तु तद्धितप्रत्ययस्य एव यदि संज्ञां यदि कुर्मः, एवमेव कृतप्रत्ययस्य प्रातिपदिकसंज्ञां न कुर्मः, परन्तु कृदन्तस्य प्रातिपदिकसंज्ञां न कुर्मः, अपि तु केवलस्य कृतप्रत्ययस्य एव प्रातिपदिकसंज्ञां कुर्मः। एवं किल? यथा कृ धातोः त्रिच् प्रत्ययः खलु क्रियते, कर्तृ इति भवति खलु, तस्य प्रातिपदिकसंज्ञा खलु उच्यते, अतः सुप्रत्ययः आयाति, अतः कर्ता इति रूपं सिद्ध्यति। तत्र त्रिच् इत्यस्य एव प्रातिपदिकसंज्ञा उच्यते, परन्तु त्रिच् यस्य अन्ते अस्ति तस्य प्रातिपदिकसंज्ञा न उच्यते यदि किं प्रयोजनम्? अनिष्टता एव भविष्यति। तद्धितविषये अपि एवमेव, एवं खलु। उपगुः कश्चन तस्य अपत्यम् इत्यस्मिन् अर्थे अणप्रत्ययः क्रियते अपत्यार्थे, तस्य केवलस्य अणः एव प्रातिपदिकसंज्ञा उक्ता चेत् किं प्रयोजनम्? अपि च अण यस्य अन्ते वर्तते, उपगु इत्यस्य अन्ते औपगव इति भवति तत्र रूपम् अणप्रत्ययान्तं, तस्य प्रातिपदिकसंज्ञा न उक्ता यदि, तर्हि तु तत्र प्रत्ययोत्पत्तिः एव न स्यात्। अपि च केवलयोः कृतप्रत्यय तद्धितप्रत्यययोः प्रातिपदिकसंज्ञायाः प्रयोजनं नास्ति वा न वा? केवलयोः कृत्तद्धितयोः प्रातिपदिकसंज्ञायाः किं प्रयोजनमस्ति? किमपि प्रयोजनं नास्ति। एकस्य कृतप्रत्ययस्य प्रातिपदिकसंज्ञा क्रियते, केवलस्य तद्धितप्रत्ययस्य प्रत्ययमात्रस्य प्रातिपदिकसंज्ञा, किमपि प्रयोजनं नास्ति। तदेव अत्र कथयति, केवलयोः कृततद्धितयोः संज्ञायाः प्रयोजनाभावात्, नाम संज्ञायां नाम प्रातिपदिकसंज्ञायाम् इत्यर्थः, प्रयोजनाभावात् संज्ञाविधौ इति निषेधोऽत्र न प्रवर्तते। नाम संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति निषेधः प्रकृते न प्रवर्तते। अतः आरम्भसामर्थ्यादेव नाम कृत्तद्धितसमासाश्च इति सूत्रे नाम कृतप्रत्ययस्य तद्धितप्रत्ययस्य च केवलस्य प्रातिपदिकसंज्ञायाः प्रयोजनाभावसामर्थ्यादेव ज्ञायते यत् प्रकृते संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति निषेधः नैव प्रवर्तते इति। समीचीनम्। अग्रे कथयति, अस्मादेव पूर्वसूत्रे संज्ञाविधावपि प्रत्ययग्रहणपरिभाषया तदन्तलाभात् प्रत्ययान्तपरिदासः इति। नाम इदानीम् अत्र उच्यते, प्राक्तनसूत्रे प्रत्ययस्य प्रातिपदिकसंज्ञायाः निषेधः उक्तः सत्यं, परन्तु प्रत्ययान्तस्य प्रातिपदिकसंज्ञायाः निषेधः उच्यते इत्यत्र किं विनिगमकम् इति चेत्, प्रकृते कृत्तद्धितग्रहणमेव वस्तुतः प्रत्ययान्तस्य प्रातिपदिकसंज्ञा न भवतु
इत्यस्मिन् विषये ज्ञापकं भवति। तदेव उच्यते। अस्मादेव पूर्वसूत्रे नाम अर्थवत् अस्माद् नाम अस्मान् नाम एतावता अस्माभिः यद्विवरणं प्रकृते श्रुतं। अस्मादेव नाम अस्मादेव ज्ञापकात् पूर्वसूत्रे नाम अर्थवतधातुप्रत्ययः प्रातिपदिकम् इत्यस्मिन् सूत्रे संज्ञाविधावपि प्रत्ययग्रहणपरिभाषया नाम प्रत्ययग्रहणे दन्ताः ग्राह्याः इति परिभाषया तदन्तलाभात् नाम प्रत्ययान्तस्य लाभः भवति इति कृत्वा प्रत्ययान्तपरिदासः नाम प्रत्ययान्तस्य परिदासः नाम निषेधः उच्यते इति। एवं खलु। अयमपि कश्चन सैद्धान्तिकः विचारः अत्र उक्तः। अग्रे कथयति केचित्तु अर्थवद् इत्यनुवर्त्य नाम प्रकृतसूत्रं प्रति अर्थवतधातुरप्रत्ययः प्रातिपदिकम् इत्यस्मात् सूत्रात् अर्थवत् इत्यस्य अनुवृत्तिं स्वीकुर्वन्ति। अर्थवद् इत्यनुवर्त्य तत्सामर्थ्यात् नाम अर्थवद् इत्यस्य सामर्थ्यात् तदन्तविधिमाहुः नाम तदन्तविधिः भवति इति आहुः इति कथयन्ति इति। नाम कृदन्तस्य तद्धितान्तस्य एव ग्रहणं भवति इत्यत्र ते गतसूत्रात् अर्थवत् इत्यस्य अनुवर्तनं कुर्वन्ति वा न वा? तेषां युक्तिः इतोपि कथम् अस्माभिः अवगन्तुं शक्या तदर्थं तु तेषाम् अस्याः युक्तेः इतोपि विस्तरेण अस्माभिः परिचयः प्राप्तव्यः। अर्थवत् केवलस्य अर्थवत् इत्यस्य ग्रहणेन कथं वा तत्र कृदन्तस्य ग्रहणम् अथवा तद्धितान्तस्य ग्रहणं क्रियेत? कदाचित् एषा विवक्षा स्याद् वा इति यत् केवलस्य कृतप्रत्ययस्य अर्थः नास्ति। तृच् कः अर्थः अस्ति? कस्मिंश्चित् अर्थे सः विधीयते। सत्यं सत्यम् एवमेव तेषां विवक्षा वर्तते। अण इति प्रत्ययः विधीयते। तस्य अणः कस्यचन अणः स्वतन्त्रः कोऽपि अर्थः नास्ति। कस्मिंश्चित् अर्थे सः अण विधीयते। केवलम् अण इति कथयामि, अपत्यार्थः गम्यते वा? न खलु। प्रकृतिः अपेक्षिता। प्रकृतिं विना केवलेन प्रत्ययेन कथं वा अर्थबोधः क्रियेत? एवं केवलं कृतप्रत्ययं तृच् इति वदामि, कोऽपि अर्थः भवति वा? अथवा लोके तथा व्यवह्रियते वा? न खलु। प्रकृतिः अपेक्षिता। कृधातोः त्रिचि विहिते सत्येव तत्र कश्चन अर्थः भवति। अतः ते किं कथयन्ति नाम केचन अर्थवतीति आनयन्तु। केवलस्य कृतप्रत्ययस्य एकाकिनः अथवा केवलस्य तद्धितप्रत्ययस्य एकाकिनः प्रातिपदिकसंज्ञायाः तु किमपि प्रयोजनं नास्ति एव खलु। नैव नाम एकाकिनः अर्थविशेषस्तु कोऽपि न भवत्येव। अर्थवती इति यदि लब्धं तर्हि प्रकृतिरपि तत्र अवश्यं स्वीकर्तव्या एव भविष्यति। तर्हि स्वतः एव कृदन्तत्वं तद्धितान्तत्वं च प्रकृते लब्धं भविष्यति। ते इत्थं प्रतिपादयन्ति। परन्तु व्याख्यात्रा तु प्रथमतया या युक्तिः नाम तन्मते सङ्गता युक्तिः तु एषैव आसीत् यत् तत्र केवलयोः प्रत्यययोः नाम केवलयोः कृतद्धितयोः प्रातिपदिकसंज्ञया प्रयोजनं नास्ति। किमपि प्रयोजनमेव नास्ति। किमपि केवलयोः अनयोः प्रातिपदिकसंज्ञया किमपि साधनीयम् इत्येव नास्ति। अतः प्रयोजनाभावात् तत्र संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति एषा परिभाषा नैव प्रवर्तते इत्युच्यते। सम्यक्। एतावद् उक्त्वा नाम सूत्रार्थं सूत्रस्य प्रयोजनम् उक्त्वा तत्र अग्रे उदाहरणं कथयति। यद्यपि समासाः इत्यस्मिन् विषये इतोपि चर्चां नारब्धवान् अस्ति, तत्र तु महान् एव शास्त्रार्थः अग्रे प्रवर्त्स्यति, तद्विषये अपि कथयिष्यति। परन्तु सद्यः एतावता तु तत्र नाम कृतः विषये तद्धितस्य च विषये एव चर्चा क्रियमाणा वर्तते। कृदन्तस्य तद्धितान्तस्य एव च अग्रे इदानीम् उदाहरणम् एषः वदन् अस्ति। समीचीनं। तत्र कथयति
कृदन्ते यथा कर्ता भर्ता एवं खलु। कृ इति शब्दः जानीमः वयं यत् कृ धातोः त्रिच् प्रत्ययः भवति, स च णुल् त्रिचौ इत्यनेन सूत्रेण विधीयते, स च त्रिच् प्रत्ययः कृत् प्रत्ययः। अतः कृ तृ धातोः गुणः भवति सार्वधातुकार्धधातुकयोः, नाम कृ इति धातुः यः स्वीक्रियते, डुक्रियकरण इति धातुः भवति, तस्य कृ इति अवशिष्यते। सम्यक्। तस्य गुणः भवति कर् तृ कर्तृ इति भवति। तस्य पुल्लिङ्गे प्रथमाविभक्तेः एकवचने कर्ता इति रूपं भवति। परन्तु कदा कर्तृ इत्यस्य प्रातिपदिकसंज्ञा उच्यते, प्रातिपदिकसंज्ञात्वात् ततः तत्र सुबुधुपत्तिः भवति। यथा ज्ञाप्रातिपदिकात् इत्यतः प्रातिपदिकात् इत्यपि इति अनुवर्तते खलु। क्व स्वौजसमौढषष्ठाभ्यां भिस् इत्यादिसूत्रं प्रति। अतः प्रातिपदिकादेव प्रत्ययोत्पत्तिः भवति, नाम सुपाम् उत्पत्तिः भवति, नान्यथा इति। अतः अस्य कृत् प्रत्ययान्तस्य अर्थात् तृच् प्रत्ययान्तस्य प्रातिपदिकसंज्ञा अपेक्षिता। अतः अत्र प्रातिपदिकसंज्ञा उच्यते। भर्ता अत्रापि भृ इति धातुः ऋकारान्तः, तस्मात् त्रिचि सति यथा कर्ता इति सिद्ध्यति तद्वत् भर्ता इत्यपि सिद्ध्यति। अस्मिंश्च विषये विस्तरेण वयम् अग्रे पठिष्यामः। अजन्तेषु एव, नाम अस्मिन्नेव प्रकरणे ऋकारान्ताः शब्दाः यदा पठिष्यन्ते तत्र विषयः स्फुटतां यास्यति। नाम ऋकारान्तानां रूपसिद्धिः कथं क्रियते इति, कथं तृ इति ता इति रूपेण परिवर्तितं भवति, तत्सर्वम् अग्रे आगमिष्यति। समीचीनं। तद्धितस्य उदाहरणं कथयति। तद्धिते यथा औपगव इत्यादि। तत्र उपगोः अपत्यं गोत्रा उपगोः अपत्यं पुमान् इत्यस्मिन् विग्रहे उपगु इति शब्दः, नाम उपगुः कश्चन जनः, तस्य नाम वर्तते उपगुः। तत्र उपगु इत्यस्मात् शब्दात् प्रत्ययः भवति। तद्धितप्रत्ययः कः? अण् केन? तस्यापत्यम् इत्यनेन तद्धितेषु पठिष्यते अग्रे। समीचीनम्। अतः अणिसति उपगु अण् आदिवृद्धिः भवति तद्धितेषु जामादेः, अग्रे पठिष्यते सूत्रम्। औपगु अण् औपगु अ धातु औपगु इत्यत्र गकारोत्तरवर्तीयः उकारः, तस्य गुणः भवति औपगो अ, तस्य अवादेशः औपग अव औपगव, ततः सुप्रत्ययः सस्यरुत्तविसर्गे सति औपगवः इति रूपं तत्र भवति सिद्धं। सम्यक्। अग्रे कथयति। नाम नाम औपगव इत्यत्र अस्माकं प्रकृते किं प्रयोजनं प्रचलति तत्र अवधानं कृतं किल। अण् इति विहितः औपगव इति यदा शब्दः सिद्धः, तस्मात् सुप्रत्ययः तावता नागन्तुं शक्नोति यावता कृत्तद्धितसमासाश्च इत्यनेन तस्य प्रातिपदिकसंज्ञा न विधीयेत। औपगव इति निष्पन्नस्य तद्धितान्तत्वं वर्तते, अर्थात् तद्धितप्रत्ययान्तत्वं वर्तते इति कृत्वा तस्य प्रातिपदिकसंज्ञा उच्यते कृत्तद्धितसमासाश्च। ततः परमेव तत्र सुप्रत्ययः भवति, सस्यरुत्तविसर्गे सति औपगवः इति रूपं सिद्धं भवति। अत्र विग्रहे च अस्माभिः उपगोः अपत्यम् इति उक्तं खलु। अपत्यम् इत्यस्य अर्थः भवति सन्ततिः। नपुंसकलिङ्गे सः शब्दः भवति। सन्ततिश्चेत् नाम अग्रे पुत्रादयः यदि पुल्लिङ्गे, पुत्रादिषु यदि कोऽपि पुल्लिङ्गे अस्ति, स्त्रीलिङ्गे वर्तते वा नपुंसकलिङ्गे वर्तते वा कस्मिंश्चिदपि लिङ्गे भवति वा, तस्य कृते अपत्यम् इति व्यवहारः अस्माभिः कर्तुं शक्यः। समीचीनम्। अग्रे उच्यते तत्र किं कथयति पश्यन्तु। ननु समासग्रहणं व्यर्थम् इति। नाम सूत्रे नैव ततः पूर्वं समासे इत्यस्य अपि उदाहरणं यच्छन् अस्ति, तदपि पश्यामः। समासे यथा राजपुरुष इत्यादि। राज्ञः पुरुषः राजपुरुषः
एवं खलु। तत्र राजन् ङस् पुरुषसु इति अलौकिकविग्रहे षष्ठी इत्यनेन समासो भवति। षष्ठी समासः, षष्ठी तत्पुरुषसमासः। ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति राजपुरुषः इति रूपं तत्र भवति सिद्धं। सम्यक्। परन्तु प्रकृते राजपुरुषः इति समासः खलु कृतः षष्ठी इत्यनेन। तदनन्तरं काचित् प्रक्रिया भवति समासे, नाम तत्र ततः प्रातिपदिकसंज्ञा कृत्तद्धितसमासाश्च इत्यनेन एव भवति। कुतः समासत्वम् अस्य वर्तते, अतः प्रातिपदिकसंज्ञा अत्र उच्यते। एवं किल। नाम राजपुरुष इति समस्तपदस्य प्रातिपदिकसंज्ञा आदौ भवति, ततः परं तत्र सुपः उत्पत्तिः भवति। अतः राजपुरुषसु, राजपुरुषस, राजपुरुषरु, राजपुरुषर, राजपुरुषः अर्थात् सस्य ऋत्वे विसर्गे सति राजपुरुषः इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततः अग्रे उच्यते अत्र कश्चन विशिष्य शास्त्रार्थः वर्तते, अपि च मूले अपि सिद्धान्तः अत्र उच्यमानः वर्तते। परन्तु तस्मिन् सिद्धान्ते नाम समासग्रहणस्य प्रयोजने यः सिद्धान्तः अग्रे अत्र उच्यमानः वर्तते, तस्य अवगमनाय अस्माभिः अत्र पूर्वपक्षाः केचन श्रोतव्याः भवन्ति। तान् पूर्वपक्षान् सम्यक् बुद्धौ संस्थापयद्भिः अस्माभिः अग्रे मूले यः अत्र समासग्रहणविषये विचारः कृतः वर्तते, तद्विषये अस्माभिः अत्र चिन्तनं करिष्यते, अथवा तस्य स्पष्टता प्राप्तुं शक्ष्यते। तदर्थम् अग्रे व्याख्यायाः क्रमः एव अत्र अनुसरणीयः। किं कथयति? ननु समासग्रहणं व्यर्थं पूर्वपक्षिणा उच्यते। नाम कृत्तद्धितसमासाश्च इत्यस्मिन् सूत्रे समासग्रहणं व्यर्थं, तन्न कर्तव्यम् इति। एवं खलु। कुतः अग्रे कथयति? समासे राजपुरुषः इत्यादिशब्दानां पूर्वसूत्रेण एव प्रातिपदिकत्वस्य सिद्धत्वात्। एवं खलु। राजपुरुषः इति शब्दः खलु साधितः अधुनैव अस्माभिः समासं कृत्वा। किं तस्य अर्थवत्वं नास्ति वा? अस्ति खलु। किं तस्य धातुभिन्नत्वं नास्ति वा? अस्ति खलु। किं तस्य प्रत्ययभिन्नत्वं नास्ति वा? अस्ति खलु। किं तस्य प्रत्ययान्तभिन्नत्वं नास्ति वा? अस्ति खलु। सर्वमपि अस्ति। अतः कुतः अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेन एव सूत्रेण प्रातिपदिकसंज्ञा कुतः न उच्यते? तेन वक्तव्या खलु, तेनैव सिद्ध्यति खलु। अतः प्रकृतसूत्रे समासस्य प्रातिपदिकसंज्ञा वक्तव्या इति अपेक्षा नास्ति। कृत्तद्धिताश्च एतावदेव सूत्रं कर्तव्यं। कृत्तद्धितसमासाश्च एवं रीत्या सूत्रं तत्र व्यर्थम्। एवं खलु। तत्र अग्रे उच्यते समासे नैव अग्रे उच्यते न च उत्तरपदोत्तरलुप्तप्रत्ययम्। इदानीं कश्चन विशिष्टः विचारः अत्र। नाम पूर्वपक्षी मध्ये आगतः अस्ति, तेन पुनः अत्र कश्चन पूर्वपक्षः उपस्थाप्यते। आदौ तु तस्य तेन स्वकीयं मतम् उपस्थापितमेव, यद्भोः प्रकृते समासग्रहणं सर्वथा व्यर्थं वर्तते। यत् अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् इत्यनेन एव तत्र सिद्धिः जायते, अतः प्रकृतसूत्रे समासग्रहणं न कर्तव्यम् इति तेन उक्तं वर्तते। तर्हि सः इदानीम् अग्रे सः पुनरपि नाम पूर्वपक्षी पुनरपि तत्र स्वकीयं पक्षं दृढं कुर्वन् कथयन् अस्ति अग्रे। किं पश्यन्तु, न च उत्तरपदोत्तरलुप्तप्रत्ययम्
राजपुरुषः इत्यत्र उत्तरपदं किं वर्तते? पुरुषः। तत्र प्रत्ययः नाम अलौकिकविग्रहः खलु कृतः अस्माभिः, राजन्नस् पुरुषसु। तदनन्तरं तदेव प्रातिपदिकसंज्ञा कृता, प्रातिपदिकसंज्ञानन्तरं सुपोधातु एतद् तद् एवं सुपोधातु प्रातिपदिकयोः इत्यनेन सुलुक् कृतः। ङस् इत्यस्यापि लुक् भवति, पुरुष इत्यस्मात् विहितः सुप्रत्ययः यः तस्यापि लुक् भवति। एवं खलु, तदेव कथयति। उत्तरपदोत्तरलुप्तप्रत्ययं प्रत्ययलक्षणेन आश्रित्य, नाम राजपुरुष इत्यत्र पुरुष एतदनन्तरं यः सुप्रत्ययः लुप्तः तं सुप्रत्ययं प्रत्ययलक्षणेन तत्र आश्रित्य, प्रत्ययलक्षणविषये तत्र तदा तदा अस्माभिः सामान्येन श्रुतं वर्तते, विशेषेण तु अस्मिन्नेव प्रकरणे अग्रे पठिष्यते। एवं खलु, प्रत्ययलक्षणेन आश्रित्य प्रत्ययान्तपरिदासः शङ्क्यः, नाम प्रत्ययान्तस्य परिदासः नाम निषेधः शङ्क्यः केन? अर्थवदधातुप्रत्ययः प्रातिपदिकम् इति। नाम पूर्वपक्षी यदा आरब्धवान् अस्ति किं नाम भोः गतसूत्रेणैव सिद्ध्यति राजपुरुष इत्यादि समासप्रयोगेषु अपि अर्थवत्सूत्रेणैव प्रातिपदिकसंज्ञा सिद्ध्यति। कृत्तद्धितसमासाश्च इत्यस्य सूत्रस्य अपेक्षैव नास्ति, नाम अस्मिन् सूत्रे समासाः इति पदग्रहणस्य अपेक्षैव नास्ति। तर्हि सः अतीव चातुर्येण इतः पूर्वम् उत्तरपक्षी समाधानं दद्यात् ततः पूर्वं स्वकीयम् उक्तं वचनम् इतोपि दृढं कुर्वन् अस्ति। नाम तत्र तदेव कथ्यते, नाम प्रत्ययलक्षणत्वं समाश्रित्य प्रत्ययान्तस्य प्रातिपदिकसंज्ञा न भवति इति गतसूत्रेण प्रातिपदिकसंज्ञा अत्र न प्राप्नोति इति यदि भवता उच्यते उत्तरपक्षिणा, तादृशी शङ्का अपि न कर्तव्या। कुतः कथयति? उत्तरपदमात्रस्य प्रत्ययान्तत्वे अपि समुदायस्य अप्रत्ययान्तत्वात् इति। उत्तरपदस्य प्रत्ययान्तत्वं भवतु नाम, परन्तु समग्रस्य समुदायस्य तु अप्रत्ययान्तत्वं नास्ति, समग्रस्य समुदायस्य तु प्रत्ययान्तत्वं नास्ति खलु। समग्रस्य समुदायस्य तु अप्रत्ययान्तत्वमेव वर्तते। सुप्रत्ययः पुरुष इत्यस्मात् विहितः, न तु समग्रात् राजपुरुष इति समुदायात् विहितः। एवं खलु। अतः तदेव अत्र उच्यमानं वर्तते, नाम अतः प्रकृते तत्र समुदायात् सुप्रत्ययः न विहितः इति कृत्वा नाम समस्तपदात् सुप्रत्ययः नाम पुरुष इति पदानन्तरं यः सुप्रत्ययः लब्धः वर्तते सः तु पुरुष इत्यस्मादेव विहितः भवति विग्रहावस्थायां, न तु समासानन्तरम् अपि सः तत्र सुप्रत्ययः विहितः भवति। प्रत्ययलक्षणत्वेन भवता आश्रितः अस्तु अङ्गीकुर्मः, परन्तु सः तु पुरुषशब्दादेव विहितः, राजपुरुष इति समग्रात् समुदायात् तु न विहितः खलु। सम्यक्। अपि च किं कथयति? प्रत्ययग्रहणे यस्मात् स विहितः तदादेः एव ग्रहणात् प्रत्ययलक्षणम् आश्रित्य प्रत्ययान्तपरिदासः न प्रवर्तते। नाम प्रकृते भवान् प्रत्ययलक्षणम् आश्रित्य यदि सुप्रत्ययम् आनयति चेदपि कथं? प्रत्ययग्रहणे यस्मात् स विहितः तदादेः ग्रहणात्, तया एव परिभाषया इदमपि उच्यते। कया परिभाषया? प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणं, तदन्तस्य ग्रहणम् उच्यते इति तु उच्यते, इति तु सत्यं, परन्तु तदादेः अपि ग्रहणं क्रियते। नाम प्रत्ययः यस्मात् विहितः सः शब्दसमुदायः, नाम तस्य समुदायस्य आदौ यः वर्तते तद् आदिसहितस्य तस्य ग्रहणं भवति इत्यपि उच्यते तया परिभाषया। तर्हि यदि भवान् वदति नाम तदादिविधिम् अत्र गृहीत्वा समुदायादेव एषः प्रत्ययः वर्तते सुप्रत्ययः, अतः प्रत्ययलक्षणत्वम् आश्रित्य प्रकृते
प्रत्ययान्ततां राजपुरुष इति शब्दस्य सम्पादयामः, ततः गतसूत्रे प्रत्ययान्तपरिदासस्य निषेधे सति तेन प्रातिपदिकसंज्ञा न प्राप्नोति, अतः प्रकृतसूत्रे समासग्रहणं कर्तव्यम् इति वदामः इति चेत् भवान् कथयति तदपि न युज्यते। कुतः? यतः भवता पूर्वमेव सिद्धान्तः प्रतिपादितः वर्तते, तत् स्मारयन्नस्मि अहं भवतः कृते इति उत्तरपक्षिणः कृते कथयति। किं कथयति पश्यन्तु। लक्षणमाश्रित्य प्रत्ययान्तपरिदासः न प्रवर्तते इति नङि सम्बुद्ध्योः इति निषेधेन ज्ञाप्यते इति पूर्वसूत्रे प्रपञ्चितत्वाच्च इति कारणद्वयम् उक्तवान् एषः। समुदायात् प्रत्ययः प्रकृतेन विहितः वर्तते। यदि कथञ्चित् भवान् तदादिविधिम् आश्रित्य समुदायात् एव अयं प्रत्ययः वर्तते इति यदि प्रतिपादयति, तर्हि भोः प्रत्ययलक्षणम् आश्रित्य प्रत्ययान्तपरिदासस्तु न प्रवर्तते एव इति भवता एव पूर्वं प्रतिपादितं वर्तते। तत्र ज्ञापकमपि उक्तं नङि सम्बुद्ध्योः इति निषेधेन ज्ञाप्यते। स च विचारः अस्माभिः गतसूत्रे विस्तरेण पठितः। अतः तत्रैव उक्तमासीत् मया यत् एतत् सम्बद्धः विचारः अग्रे अपि आगमिष्यति, अतः अत्र अवधानं कुर्वन्तु। सम्यक्। तर्हि नङि सम्बुद्ध्योः इति निषेधेन ज्ञाप्यते इति पूर्वसूत्रे प्रपञ्चितत्वात्। अतः तत्र नाम प्रत्ययान्तस्य प्रातिपदिकसंज्ञा न भवति इति प्रत्ययलक्षणे कर्तव्ये न प्रवर्तते। अतः गतसूत्रेण एव प्रातिपदिकसंज्ञा प्राप्नोति खलु। प्रकृतसूत्रे समासग्रहणम् अनपेक्षितम् इति पूर्वपक्षी सम्यक् सिद्धतां कृत्वा स्वकीयं पक्षम् उपस्थापितवान् अस्ति। परन्तु तथापि कियन्तः वा पूर्वपक्षाः स्युः, एते पूर्वपक्षाः सर्वेपि सूत्रकारेण आदौ बुद्धौ सम्यक् आलोचिताः। ततः परं विचिन्त्य एव तेन अतीव सूक्ष्मेक्षिकाया एव तेन समासग्रहणं कृतं वर्तते। महत् किमपि प्रयोजनं तस्य प्रकृते वर्तते, यच्च अस्माभिः अधुना समासग्रहणस्य प्रयोजनम् अग्रे पठनीयम् अस्ति। सम्यक्। अतः कथयति, किं कथयति इत्यतः आह नाम अतः आह किं आह पूर्वसूत्रेण इत्यादिना। मूले पश्यन्तु किं कथयति। पूर्वसूत्रेण सिद्धे नाम राजपुरुष इत्यत्र पूर्वसूत्रस्य प्रवृत्तिर्नास्ति इति वयं न वदामः, अङ्गीकुर्मः। पूर्वसूत्रेण भवति प्रवृत्तिः भवति, तेन अत्र प्रातिपदिकसंज्ञा भवितुम् अर्हति, अङ्गीकुर्मः। तेनैव प्रातिपदिकसंज्ञा सिद्धा भवति, अङ्गीकुर्मः। तर्हि तत्र भवता श्रुतं स्यात्, भोः पूर्वपक्षिन् किं श्रुतं स्यात्, सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेन सिद्धिर्जाता यदि, तर्हि तथापि तदेव कार्यं कर्तुं विधिः आरब्धः नाम गतसूत्रेण एव राजपुरुष इत्यादि समासेषु प्रातिपदिकसंज्ञा सिद्धा। तथापि प्रकृते समासग्रहणं कृतं। किमर्थं कृतं? तत्र अवश्यं समासविषयकम् अथवा वाक्यविषयकं वा विशिष्टं तत्र नियमं वक्तुम् इच्छति सूत्रकारः, अथवा तादृशं नियमं ज्ञापयितुम् इच्छति सूत्रकारः। स च नियमः अत्र तेन ज्ञापितः वर्तते इत्यर्थः। तदेव उक्तं खलु मूले, किं पूर्वसूत्रेण सिद्धे समासग्रहणं नियमार्थं। यद्भोः एतत् सर्वमत्र प्रकृते नियमार्थं वर्तते, स च नियमः भवता आदौ ज्ञातव्यः, श्रोतव्यः। ततः परं भवतः स्पष्टता भविष्यति यत् प्रकृते किमर्थं समासग्रहणं कृतं वर्तते। समीचीनम्। एतावत्पर्यन्तम् अस्माभिः समासग्रहणं न कर्तव्यं, पूर्वसूत्रेणैव सिद्धिर्भवति इति ये पक्षाः श्रुताः ते बुद्धौ स्थापनीयाः। नियमः कः ज्ञाप्यते समासग्रहणेन, समासविषयकः, तं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य तृतीयः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।